शनि स्तोत्रं विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः श्री शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे पाठे विनियोगः। दशरथ उवाच पूर्णोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनि पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पश्वो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरुपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। किलेर्यवीर्मा सगुडा अन्नदानेर्लोहेन नीलाम्बरदानतो वा प्रीणात्रिमन्त्रेर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वते पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारुग्यजुषाममूर्तिः तस्मै नमः श्रीरविनन्दनाय। सन्यष्टकं यः प्रयतः प्रभाते नित्यं सपुत्रे पशुबान्धवेश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरी शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरः कृता पीडा न कदाचित् भविष्यति। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्कण्डसम्भूतं तं नमामि शनैश्चरम्। इति श्रीदशरथकृतं शनैश्चरस्तोत्रं सम्पूर्णम्।